तस्य तद्वचनं श्रुत्वा रामस्याक्लिष्टकर्मणः शूद्रयोन्यां प्रसूतोऽस्मि शङ्कुको नाम नामतः प्रार्थये रामस्य शरीरो महायशः विद्याहं वदे रामदेवलोकजिगीषया शूद्रं मां विद्धि काकुत्स्थतव उग्रं समास्थितं भाषतस्तस्य शूद्रस्य खड्गं रुचिरप्रभं शिरश्चिरशोषाद्विमलं शिरश्चिच्छेदराघवः अस्मिन् शूद्रे हते देवाः सेन्द्राः साग्निपुरोगमाः पुष्पवृष्टिर्महत्यासीत् दिव्यानां सुसुगन्धिनां वायुमुक्तानां सर्वतः प्रपपातः प्रीताश्चाब्रुवन् रामं देवाः सत्यपराक्रमं सुरकार्यमिदं सौम्य सुकृतन्ते महामते गृहाण च परं सौम्य गत्वा विच्छस्यरिन्दमा सर्वभाङ्गहि शूद्रोऽयं त्वत्कृते रघुनन्दन देवानां भाषितं श्रुत्वा राघवः सुसमाहितः प्राञ्जलिर्वाक्यं सहस्राक्षं पुरन्दरं यदि देवाः प्रसन्ना मे द्विजपुत्रस्य जीवतु ममापचाराद्यातोऽसौ ब्राह्मणस्यैकपुत्रतः प्रातःकालेन नीतो वैवस्वदक्षयं तञ्जीवयथ भद्रं वो नानृतं कर्तुमर्हथा श्रुतोऽर्थो मे जीवयिष्यामि ते सुतं राघवस्य तु तद्वाक्यं श्रुत्वा विबुधसत्तमाः निर्वृतो भव काकुत्स्थोऽस्मिन्नहनिबालकः भूयः समेतश्चापि बन्धुभिः यस्मिन् मुहूर्ते काकुत्स्थशूद्रोऽयं विनिपातितः मुहूर्ते बालोऽसौ जीवेन समयुज्यता स्वस्ति प्राप्नुहि भद्रं ते साधुजामनरर्षभाः द्रष्टुमिच्छामि राघव तस्य दीक्षा समाप्ता हि ब्रह्मर्षे स्वहाद्युते वर्षं जलशय्यां समासतः काकुत्स्थतद्गमिष्यामो मुनिं समभिनन्दितुम् पञ्चाप्यागच्छ भद्रं ते द्रष्टुं तमृषि सत्तमं तथेति प्रतिज्ञाय देवानां रघुनन्दनः पुष्पकं हेमभूषितं ततो देवाः प्रयातास्ते विमानैर्बहुविस्तरैः दृष्ट्वा देवान् सम्प्राप्तारगस्त्यस्तपसा निधिः धर्मात्मा सर्वां स्थानविशेषतः गृह्यतः पूजां सम्पूज्य च महामुनिम् गतेषु तेषु काकुत्स्थः पुष्पकादवरुह्य च सोऽभिवाद्य महात्मानं ज्वलन्तमिव तेजसा आदित्यं परमं प्राप्य उवाच महातेजाः कुम्भयो निर्महातपाः स्वागतन्ते नरश्रेष्ठदृष्ट्या प्राप्तोऽसि राघव मे बहुमतो रामगुणैर्बहुभिरुत्तमैः पूजनीयश्च मम नित्यं हृदि स्थितः कथयन्त्यत्वामागतं शूद्रघातिनं ब्राह्मणस्य धर्मेण त्वया जीवापितः सुतः श्यताञ्चे हर्जनी सकाशे मम राघव ते पुष्पकेण त्वं गन्तासि पुरमेव हि हि नारायण श्रीमांस्त्वयि सर्वं प्रतिष्ठितं प्रभुः सर्वदेवानां पुरुषस्त्वं सनातनः इदं चाभरणं सौम्य निर्मितं विश्वकर्मणा दिव्येन वपुषा दीप्यमानं स्वतेजसा प्रतिगृह्णीष्वकाकुत्स्थमत्प्रियं कुरु राघव सुमहत्फलमुच्यते भरणे हि भवान् शक्तस्येन्द्राणां मरुतामपि स्तरयितुं सेन्द्रानपि दिवौकसा प्रदास्ये विधिवत् प्रतीच्छ नराधिप दिव्यमाभरणं चित्रं प्रदीप्तमिव भास्करम् अथोवाच महात्मानमिक्ष्वाकूणां महारथः रामो मतिमतां श्रेष्ठः क्षत्रधर्ममनुस्मरन् प्रतिगृहोऽयं भगवन् ब्राह्मणस्य विगर्हितः गृह्णीयां क्षत्रियोऽहं वै कथं ब्राह्मणपुङ्गव ब्राह्मणेन विशेषेण दत्तं तद्वक्तुमर्हसि एवमुक्तस्य रामेण प्रत्युवाच महाऋषिः आसनकृतयुगे राम ब्रह्मभूते पुरायुगे पार्थिवाः प्रजाः सर्वाः सुराणां शतक्रतुः प्रजादेव देवेशं राजार्थं समुपाद्रवन् सुराणां स्थापितो राजा त्वया देवशतक्रतुः प्रगच्छनो हि लोकेश पार्थिवं नरपुङ्गवम् यस्मै पूजां प्रयुञ्जानात् भूतपापश्चरेमहि नमसामो विना राज्ञा एष नो निश्चयः परः प्रजानां वचनं श्रुत्वा निश्चयित्वार्थमुत्तमम् ततो ब्रह्मासुरश्रेष्ठो लोकपालान् समाहूया प्रवीत् सर्वान् तेजो भागान् प्रयच्छत ततो दुर्दुर्लोकपालाः सर्वे भागान् स्वतेजसः ततो ब्रह्मा यतो जातः क्षुपो नृपः ॐ ब्रह्मालोकपालानां सहांशैः समयोजयत प्रजानामीश्वरं क्षुपम् तदेन्द्रेण च भागेन महीमाज्ञापयन् नृपः भागेन वपुः पुष्यति औवेरेण तु भागेन वित्तमासान् ददौ तदा भवद्भागस्तेन शास्ति स्पसः प्रजा त्रयेन्द्रेण नरश्रेष्ठभागेन रघुनन्दना भद्रन्ते तारणार्थं मम प्रभो तस्य तद्वचनं श्रुत्वा ऋषेः परमधार्मिकम् रामः प्रतिजग्राह मुनेराभरणं वरम् प्रतिगृह्य ततो रामस्तदाभरणमुत्तमम् आगमन्तस्य दीप्तस्य पृष्ठमेवोपचक्रमे दिव्यं वपुषा युक्तमुत्तमम्
उत्तमम् कुतूहलितया ब्रह्मन् पृच्छामि त्वां महायशः एवं ब्रुवति काकुत्स्थे मुनिर्वाक्यपथा ब्रवीत् यथावृत्तं पुरात्रेतायुगे युगे रमणीयप्रदेशेऽस्मिन् वने दृष्टवानहम् आश्चर्यं मे महाबाहो दानमाश्रित्य केवलम् श्रीमद्रामायणे उत्तरकाण्डे षट्सप्ततितमः सर्गः अथ सप्तसप्ततितमः सर्गः ओं पुरा त्रेतायुगे राम बभूव बहुविस्तरम् समन्ताद्योजनशतं विमृगं तस्मिन् निर्मानुषेरण्ये कुर्वाणस्तप उत्तमम् महाक्रमितुं सौम्य तदरण्यमुपागमम् तस्य रूपमरण्यस्य निर्देष्टुं न शशाकः सुखास्वादैर्बहुरूपैश्च पादपैः स्यारण्यस्य मध्ये सरोजनमागतम् हंसकाण्डवाकीर्णं चक्रवाकोपशोभितं पद्मोत्पलसमाकीर्णं सपतिक्रान्तशैवलम् तदाश्चर्यमिवात्यर्थं सुखास्वादमनुत्तमम् रजस्कन्तथाक्षोभ्यं श्रीमत्पक्षिगणायुतम् समीपे तस्य सरसो महदद्भुतमाश्रमम् पुराणं पुण्यमत्यर्थं तपस्वि जनवर्जितम् तत्राहमसं रात्रिं नैदार्घी पुरुषर्षभा एकाल्यमुत्थाय सरसदुपचक्रमे यथापश्यं शवं तत्र सुपुष्टमजरं क्वचित् पङ्क्तिभेदेन पुष्टाङ्गं समाश्रितसरोवरम् छन्दमपरया लक्ष्म्या तस्मिन् स्तोषाश्रेन्वा चिन्तयामोऽहं मुहूर्तं तत्र राघव शिरोऽस्मि सरस्तीरे किन्विदं स्यादिति प्रभो पश्यं मुहूर्तेन दिव्यमद्भुतदर्शनम् विमानं परमोदारं हंसयुक्तं मनोजवम् अत्यर्थं स्वर्गिणन्तं उपास्ते सरसां वीरसहस्रं दिव्यभूषणम् अत्यर्थं स्वर्गिणम् अत्यर्थं स्वर्गिणं तत्र विमाने रघुनन्दन विमाने अत्यर्थं स्वर्गिणं तत्र विमाने रघुनन्दन अत्यर्थं स्वर्गिणं तत्र विमाने रघुनन्दन उपास्ते सरसां वीरसहस्रं दिव्यभूषणम् गायन्ति दिव्यगेयानि वादयन्ति तथा श्रेयन्ति तथा चान्या नृत्यन्ति तथा पराश्चन्द्ररश्मा रश्म्याभैर् हेमदण्डैश्च चामरैः सिंहासनं त्यक्त्वा मेरुकूटमिवांशुमाशवं भक्षयामास सस्वर्गे रघुनन्दनः भुक्त्वा यथा कामं मांसं बहु सुपीवरम् अवतीर्य सरस्वर्गे सम्प्रष्टुमुपचक्रमे उपस्पृश्य यथा न्यायं सस्वर्गे रघुपुङ्गवा आरोढमुपचक्राम विमानवरमुत्तमम् महं देवसङ्काशमारोहन्तमुदीक्ष्य वै वाक्यं स्वर्गिणं पुरुषर्षभा भगवान् देवसङ्काश आहारश्च विगर्हितः येदं भुज्यते सौम्य किमर्थं वक्तुमर्हसि स्यादेदृशो भाव आहारो देवसम्मतः आश्चर्यं वर्तते सौम्य श्रोतुमिच्छामि तत्त्वतः उपैकमन्ये तव भक्ष्यमिदं शवम् एवमुक्तः स नरेन्द्रनाकी कौतूहलात् सूर्णतया गिरा च वाक्यं मम सर्वमेतत् सर्वं तथा चाकथयन्मवेति श्रीमद्रामायणे उत्तरकाण्डे सप्तसप्ततितमः सर्गः अष्टसप्ततितमः सर्गः ओं श्रुत्वा तु भाषितं वाक्यं मम रामशुभाक्षरम् प्रत्युवाचेदं सस्वर्गे रघुनन्दन ब्रह्मन् पुरावृत्तं ममैतत् सुखदुःखयोः रमणीयं हि यथा पृच्छसि मां द्विज वैदर्भको राजा पिता मम महायशः विख्यातस्त्रिषु लोकेषु वीर्यवान् पुत्रद्वयं ब्रह्मन् द्वाभ्यां स्त्रीभ्यामजायत श्वेतविख्यातो यवीयान् सुरथो भवत् ततः पितरिस्वर्याते पौरा मामभ्यषेचयन् कृतवान् राज्यं धर्मं च सुसमाहितः एवं वर्षसहस्राणि समतीतानि सुव्रता कारयतो ब्रह्मन् प्रजाधर्मेण रक्षतः निमित्ते कस्मिंश्चित् विज्ञातायुर्द्विजोत्तमा धर्मं हृदिन्यस्य ततो वनमुपागमम् सोऽहं वनमिदं दुर्गं मृगपक्षिविवर्जितं तपश्चर्तुं प्रविष्टोऽस्मि समीपे सरसः शुभे सुरथं राज्ये किमिषिच्य महीपतिम् इदं सरस्समासाद्य तपस्तप्तं मया चिरम् सोऽहं वर्षसहस्राणि तपस्त्रीणि महावने दुष्करं प्राप्तो ब्रह्मलोकमनुत्तमम् मे स्वर्गभूतस्य क्षुत्पिपासे द्विजोत्तमाधेते परमोदार ततोऽहं व्यथितेन्द्रियः त्रिभुवनश्रेष्ठं पितामहमुवाचः ब्रह्मलोकोऽयं क्षुत्पिपासा विवर्जितः अस्यायं कर्मणः पाकः क्षुत्पिपासानुगोह्यहम् आहारः कश्च मे देव तन्मे ब्रूहि पितामह पितामहस्तु मामाहतवाहारस्तु देवजा निस्वानि मांसानि तानि भक्षय नित्यशः शरीरं त्वया पृष्टं कुर्वता तव उत्तमम् अनुत्तं रोहते श्वेत न कदाचिन्महामते तेस्ति सूक्ष्मापि वने
वने सत्त्वनिषेविते पुरातु भिक्षमाणाय भिक्षावैतये कृपान्द्राभयस्मादतिथयेऽपि वै सूक्ष्मोऽपि ॐ यामेव रात्रिं शत्रुघ्नः पर्णशालामुपाविशत् तामेव रात्रिं सीतापि प्रसूता तारकद्वयम् ततोऽर्धरात्रसमये बालका मुनिदारकाः वाल्मीकेः प्रियमाचख्युः सीतायाः प्रसवं शुभम् भगवन् रामपत्नी सा प्रसूता दारकद्वयम् ततो रक्षां महातेजः कुरु भूतविनाशिनी तेषां तद्वचनं श्रुत्वा महर्षिः समुपागमत् बालचन्द्रप्रतीकाशौ देवपुत्रौ महौजसौ जगाम तत्र हृष्टात्मा ददर्श च कुमारकौ भूतघ्नी भूतघ्नीचाकरोत्ताभ्यां रक्षां रक्षो विनाशिनी कुशमुष्टिमुपादाय लवञ्चैव तुत्सद्विजः वाल्मीकिः प्रददौताभ्यां रक्षां भूतविनाशिनी यस्तयोः पूर्वजो जातः सकृषैर्मन्त्रसत्कृतैः मार्जनीयस्तु तदा कुश इत्यस्य नाम तत् यश्चावरो भवेत्ताभ्यां लवेन स समाहितः मार्जनीयो वृद्धाभिः लव इत्येव नामतः एवं कुशलवो नाम्ना तामुभो यमजातकौ कृताभ्यां च नामभ्यां ख्यातियुक्तौ भविष्यतः तां रक्षां जगृहस्ताश्च मुनिहस्तात् समाहिताः अकुर्वंश्च ततो रक्षान्तयोर्विगतकल्मषः तथा तां क्रियमाणां च वृद्धाभिर्जनमनावच संकीर्तनं च रामस्य सीतायाः प्रसवौ शुभौ अर्धरात्रे तु शत्रुघ्नः शुश्रामसुमहत्प्रियम् पर्णशालां ततो गत्वा मातर्दिष्ट्येति चाब्रवीत् तथा तस्य प्रहृष्टस्य शत्रुघ्नस्य महात्मनः वार्षिकी रात्रिश्रावणी लघुविक्रमा प्रभाते सुमहावीर्यः कृत्वा पौर्वाणिकीं क्रियाम् प्राञ्जलिरामन्त्रीयौ पश्चान्मुखः पुनः स गत्वा यमुनातीरं सप्तरात्रोषितः पथि पुण्यकीर्तीनामाश्रमे वसमाभ्ययात् समभ्ययात् स तत्र मुनिभिः सार्धं भार्गवप्रमुखैर्नृपः रूपाभिर्वासञ्चक्रे महायशाः सकाञ्चनाद्यैर्मुनिभिः समेतो रघुप्रवीरो रजनीं तदानीं तथा प्रकारैर्बहुभिर्महात्मा विरामयामास नरेन्द्रसूनुः इति श्रीमद् रामायणे उत्तरकाण्डे षट्षष्टितमः सर्गः षट्षष्टितमः सर्गः अथ सप्तषष्टितमः सर्गः ओम अथ रात्र्यां प्रवृत्तायां शत्रुघ्नो भृगुनन्दनं प्रच्छ्यवनं विप्रं लवणस्येथा बलं शूलस्य च बलं ब्रह्मन् के च पूर्वं विनाशिताः शूलमुखेन द्वन्द्वयुद्धमुपागता तस्य तद्वचनं श्रुत्वा शत्रुघ्नस्य महात्मनः तेजाश्यवनो रघुनन्दनम् असङ्ख्येयानि कर्माणि यान्यस्य रघुनन्दना वंशप्रभवे यद्वृत्तं तच्छृणस्व मे अयोध्यायां पुरा राजा युवनाश्वस्तोबली कृत्वा पृथिवीं कृत्स्नां शासने पृथिवीपतिः सुरलोकमितो जेतुमुद्योगमकरो नृपः सुरलोकमितो जितः उद्योगमकरो नृपः इन्द्रस्य च भजन्ति सुराणां च मान्धातरिकृतोद्योगे देवलोकजिगीषया महात्मनार्धासनेन शक्रस्य राज्यार्थेन च पार्थिवः यमानः सुरगणैः प्रतिज्ञामध्यरोहत तस्य पापमभिप्रायं विदित्वा पाकशासनः पूर्वमिदं वाक्यमुवाच युवनाश्वजम् राजा त्वं मानुषे लोके न तावत् पुरुषर्षभा पृथिवीं वश्यां देवराज्यमेच्छसि समग्राते मेदिनी निखिलावश देवराज्यं कुरुष्वेह संहृत्य बलवाहनः इन्द्रमेवं ब्रुवाणन्तमान्धाता वाक्यमब्रवीत् प्रतिहतं शासनं पृथिवीतले तमुवाच सहस्राक्षो लवणो नाम राक्षसः तच्छ्रुत्वा विप्रिजङ्घोरं सहस्राक्षेण भाषितम् मुखो राजा व्याहर्तुन्न शशाकः आमन्त्र्यतु सहस्राक्षं हर्या किञ्चिदवाङ्मुखः श्रीमान्नरेश्वरः सकृत्वा हृदये वर्षं सुभृत्य बलवाहनः पुत्रं वशे कर्तुमरिन्दमः सकाङ्क्षमाणो लवणं युद्धाय पुरुषर्षभः सम्प्रेषयामास सकाशं लवणस्य हि सगत्वा विप्रियाण्याह बहूनि बहूनः सुतं वदन्तमेव तन्दूतं भक्षयामास राक्षसः शिराजमाणे दूते तु राजा क्रोधसमन्वितः तयामास तद्रक्षशलवृष्ट्या समन्ततः प्रहस्कितद्रक्षः शूलं जग्राह पाणिना सानुबन्धस्य मोचायुधमुत्तमम् तच्छूलं दीप्यमानं तु सभृत्य बलवाहनम् भस्मीकृत्वा नृपभूयो लवणस्यागमत्करम् एवं स राजा सुमहान्
हतः स बलवाहनः शूलस्य तु बलं सौम्य अप्रमेयमनुत्तमम् स्वप्रभाते तु लवणं वधिष्यसि न संशयः गृहीतायुधं क्षिप्रं ध्रुवो हि विजयस्तव लोकानां स्वस्ति चैव स्यात् कृते कर्मणि च त्वया एतत्ते सर्वमाख्यातं लवणस्य दुरात्मनः शूलस्य च बलं घोरमप्रमेयं नरर्षभ विनाशश्चैव मान्धातुर्यत्तेनाभूच्च पार्थिव स्वप्रभाते लवणं महात्मन् वधिष्यसे नात्र तु संशयो मे शूलं विना निर्गतमाशिषार्थे ध्रुवो जयस्ते भविता नरेन्द्र ध्रुवो जयस्ते मामिषार्थे शूलं विना निर्गतमामिषार्थे ध्रुवो जयस्ते भविता नरेन्द्र इति श्रीमद्रामायणे उत्तरकाण्डे सप्तषष्टितमः सर्गः अथ अष्टषष्टितमः सर्गः ॐ कथां कथयतां तेषां जगञ्चाकाङ्क्षतां शुभम् यतीताजनी शीघ्रं शत्रुघ्नस्य महात्मनः ततः प्रभाते विमले तस्मिन् काले स राक्षसः सुराधीरो भक्ष्याहार प्रचोदितः एतस्मिन्नन्तरे वीरः शत्रुघ्नो यमुनान्नदी मधुपुरद्वारि धनुष्पाणिरतिष्ठत दिवसे प्राप्ते क्रूरकर्मा स राक्षसः बहुसहस्रं प्राणिनां भारमुद्वहन् ततो ददर्श शत्रुघ्नं स्थितं द्वारे वाजन्तो रक्षः किमनेन करिष्यसि ईदृशानां सहस्राणि सायुधानां नराधमा भक्षितानि मया रोषात् कालमाकाङ्क्षसे नु किम् आहारश्चास्य सम्पूर्णो ममायं पुरुषाधमा अयं प्रविष्टोऽद्य मुखं कथमासाद्य दुर्मते तस्यैवं भाषमाणस्य हसतश्च मुहुर्मुहुः शत्रुघ्नो वीर्यसम्पन्नो रोषाश्रूण्यवासृजत् तस्य रोषाभिभूतस्य शत्रुघ्नस्य महात्मनः यो मया मरीच्यस्तु सर्वगात्रैर्विनिष्पतन् उवाच स सुसंक्रुद्धः शत्रुघ्नस्तं निशाचरं योद्धुमिच्छामि दुर्बुद्धे द्वन्द्वयुद्धं त्वया सह पुत्रो दशरथस्याहं भ्राता रामस्य धीपतः शत्रुघ्नो नित्यशत्रुघ्नो वधाकाङ्क्षी तवागतः तस्य मे युद्धकामस्य द्वन्द्वयुद्धं प्रदीयताम् शत्रुस्त्वं सर्वभूतानां न मे जीवनं गमिष्यसि तस्मिंस्तथा ब्रुवाणे तु राक्षसः प्रहसन्निव प्रतिवादनश्रेष्ठं दिश्या प्राप्तो दुर्मते मम मातृश्मसुर्भ्राता रावणो राक्षसाधिपः ततो रामेण दुर्बुद्धे स्त्रीहेतोः पुरुषाधमा च सर्वं मया क्षान्तं रावणस्य कुलक्षयम् अवज्ञां पुरतः कृत्वा मया यूयं विशेषतः हताश्च हि मे सर्वे परिभूतास्तृणं यथा भूताश्चैव भविष्याश्च यूयं च पुरुषाधमा तस्य ते युद्धकामस्य युद्धं दास्यामि दुर्मते पञ्चमुहूर्तं तु यावदायुधमानये यादृशं तुभ्यं सज्जये यावदयुधं तमुवाच शत्रुघ्नः क्वमे जीवनं गमिष्यसि शत्रुर्यदृच्छया दृष्टो न मोक्तव्यः कृतात्मना विक्लवया बुद्ध्या प्रसरं शत्रवे ददौ सहतो मन्दबुद्धिस्त्वाद्यथा दृष्टं कुरु जीवलोकं शरे ॐ यामेव रात्रिं शत्रुघ्नः पर्णशालामुपाविशत् तामेव रात्रिं सीतापि प्रसूता तारकद्वयम् ततोऽर्धरात्रसमये बालका मुनिदारकाः वाल्मीकेः प्रियमाचख्युः सीतायाः प्रसवं शुभम् भगवन् रामपत्नी सा प्रसूता दारकद्वयम् ततो रक्षां महातेजः कुरु भूतविनाशिनी तेषां तद्वचनं श्रुत्वा महर्षिः समुपागमत् बालचन्द्रप्रतीकाशौ देवपुत्रौ महौजसौ जगाम तत्र हृष्टात्मा ददर्श च कुमारकौ भूतघ्नीं भूतघ्नीचाकरोत्ताभ्यां रक्षां रक्षो विनाशिनी कुशमुष्टिमुपादाय लवञ्चैव तुत्सद्विजः वाल्मीकिः प्रददौताभ्यां रक्षां भूतविनाशिनी यस्तयोः पूर्वजो जातः सकृशैर्मन्त्रसत्कृतैः मार्जनीयस्तु तदा कुश इत्यस्य नाम तत् यश्चावरो भवेत्ताभ्यां लवेन स समाहितः मार्जनीयो वृद्धाभिः लव इत्येव नामतः एवं कुशलवो नाम्ना तावुभो यमजातकौ कृताभ्यां च नामभ्यां ख्यातियुक्तौ भविष्यतः तां रक्षां जगृहस्ताश्च मुनिहस्तात् समाहिताः अकुर्वंश्च ततो रक्षान्तयोर्विगतकल्मषः तां क्रियमाणां च वृद्धाभिर्जनमनावच संकीर्तनं च रामस्य सीतायाः प्रसवौ शुभौ अर्धरात्रे तु शत्रुघ्नः शुश्रामसुमहत्प्रियम् पर्णशालां ततो गत्वा मातर्दिष्ट्येति चाब्रवीत् तथा तस्य प्रहृष्टस्य शत्रुघ्नस्य महात्मनः वार्षिकी रात्रिश्रावणी लघुविक्रमा प्रभाते सुमहावीर्यः कृत्वा पौर्वाणिकीं क्रियाम् प्राञ्जलिरामन्त्रीयौ पश्चान्मुखः पुनः स गत्वा यमुनातीरं सप्तरात्रोषितः पथि पुण्यकीर्तीनामाश्रमे वसमाभ्ययात् समभ्ययात् स तत्र मुनिभिः सार्धं भार्गवप्रमुखैर्नृपः रूपाभिर्वासञ्चक्रे महायशाः सकाञ्चनैः सकाञ्चनाद्यैर्मुनिभिः समेतो
युक्तो रघुप्रवीरो रजनीं तदानीं तथा प्रकारैर्बहुभिर्महात्मा विरामयामासं नरेन्द्रसूनुः इति श्रीमद् रामायणे उत्तरकाण्डे षट्षष्टितमः सर्गः षट्षष्टितमः सर्गः अथ सप्तषष्टितमः सर्गः ओम अथ रात्र्यां प्रवृत्तायां शत्रुघ्नो भृगुनन्दनं प्रच्छ्यवनं विप्रं लवणस्य यथा बलं शूलस्य च बलं ब्रह्मन् के च पूर्वं विनाशिताः शूलमुखेन द्वन्द्वयुद्धमुपागताः तस्य तद्वचनं श्रुत्वा शत्रुघ्नस्य महात्मनः तेजाश्यवनो रघुनन्दनम् असङ्ख्येयानि कर्माणि यान्यस्य रघुनन्दन वंशप्रभवे यद्वृत्तं तच्छृणुष्व मे अयोध्यायां पुरा राजा युवनाश्वस्तोपरि कृत्वा पृथिवीं कृत्स्नां शासने पृथिवीपतिः सुरलोकमितो जेतुमुद्योगमकरो नृपः सुरलोकमितो जितः उद्योगमकरो नृपः इन्द्रस्य च भजन्तीव्रं सुराणां च महात्मनां मान्धातनिकृतोद्योगे देवलोकजिगीषया अर्धासनेन शक्रस्य राज्याद्धेन च पार्थिवः यमानः सुरगणैः प्रतिज्ञामध्यरोहत तस्य पापमभिप्रायं विदित्वा पाकशासनः पूर्वमिदं वाक्यमुवाच युवनाज्वजम् राजा त्वं मानुषे लोके न तावत् पुरुषर्षभा पृथिवीं वश्यां देवराज्यमेच्छसि समग्राते मेदिनी देवराज्यं कुरुष्वेह संहृत्य बलवाहनः इन्द्रमेवं ब्रुवाणन्तं मान्धाता वाक्यमब्रवीत् चक्रप्रतिहतं शासनं पृथिवीतले तमुवाच सहस्राक्षो लवणो नाम राक्षसः मधुपुत्रो मधुवनेन आज्ञां ते कुरुते नघ तच्छ्रुत्वा विप्रिजङ्घोरं सहस्राक्षेण भाषितं व्रीडितो वाङ्मुखो राजा व्याहर्तुं न शशाकः आमन्त्र्यतु सहस्राक्षं हर्या किञ्चिदवाङ्मुखः श्रीमान् सकृत्वा हृदये वर्षं सभृत्य बलवाहनः पुत्रं वशे कर्तुमरिन्दमः सकाक्षमाणो लवणं युद्धाय पुरुषर्षभः सम्प्रेषयामास सकाशं लवणस्य हि सगत्वा विप्रियाण्याह बहूनि मधुनस्सुतं वदन्तमेवं तन्दूतं भक्षयामास राक्षसः शिराजमाणे दूते राजा क्रोधसमन्वितः अर्दयामास तद्रक्षशलवृष्ट्या समन्ततः प्रहस्कितद्रक्षशूलं जग्राह पाणिना सानुबन्धस्य मोचायुधमुत्तमम् तच्छूलं दीप्यमानं तु सभृत्य बलवाहनम् भस्मीकृत्वा नृपभूयो लवणस्यागमत्करम् एवं स राजासु महान् हतः स बलवाहनः शूलस्य तु बलं सौम्य अप्रमेयमनुत्तमम् स्वप्रभाते तु लवणं वधिष्यसि न संशयः गृहीतायुधं क्षिप्रं ध्रुवो हि विजयस्तव लोकानां स्वस्ति चैव स्यात् कृते कर्मणि च त्वया एतत्ते सर्वमाख्यातं लवणस्य दुरात्मनः शूलस्य च बलं घोरमप्रमेयं नरर्षभ विनाशश्चैव मान्धातुर्यत्तेनाभूच्च पार्थिवा स्वप्रभाते लवणं महात्मन् वधिष्यसे नात्र तु संशयो मे शूलं विना निर्गतमाशिषार्थे ध्रुवो जयस्ते भविता नरेन्द्र ध्रुवो जयस्ते शूलं विना निर्गतमामिषार्थे ध्रुवो जयस्ते भविता नरेन्द्र इति श्रीमद् रामायणे उत्तरकाण्डे सप्तषष्टितमः सर्गः अथ अष्टषष्टितमः सर्गः ओम कथां कथयतां तेषां जगञ्चाकाङ्क्षतां शुभम् यतीताजनी शीघ्रं शत्रुघ्नस्य महात्मनः ततः प्रभाते विमले तस्मिन् काले स राक्षसः सुराधीरो भक्ष्याहार प्रचोदितः एतस्मिन्नन्तरे वीरः शत्रुघ्नो यमुनान्नदी मधुपुरद्वारि धनुष्पाणिरतिष्ठत दिवसे प्राप्ते क्रूरकर्मा स राक्षसः बहुसहस्रं प्राणिनां भारमुद्वहन् ततो ददर्श शत्रुघ्नं स्थितं द्वारि रथागतमाजन्तो रक्षः किमनेन करिष्यसि ईदृशानां सहस्राणि सायुधानां नराधमा भक्षितानि मया रोषात् कालमाकाङ्क्षसे नु किम् आहारश्चास्ति सम्पूर्णो ममायं पुरुषाधमा प्रविष्टोऽद्य मुखं कथमासाद्य दुर्मते तस्यैवं भाषमाणस्य हसतश्च मुहुर्मुहुः शत्रुघ्नो वीर्यसम्पन्नो रोषात् शून्यवासृजत् तस्य रोषाभिभूतस्य शत्रुघ्नस्य महात्मनः यो मया मरीच्यस्तु सर्वगात्रैर्विनिष्पतन् उवाच स सुसंक्रुद्धः शत्रुघ्नस्तं निशाचरं योद्धुमिच्छामि दुर्बुद्धे द्वन्द्वयुद्धं त्वया सह पुत्रो दशरथस्याहं भ्राता रामस्य धीपतः शत्रुघ्नो नित्यशत्रुघ्नो वधाकाङ्क्षी तवागतः तस्य मे युद्धकामस्य द्वन्द्वयुद्धं प्रदीयताम् शत्रुस्त्वं सर्वभूतानां न मे जीवनं गमिष्यसि तस्मिंस्तथा ब्रुवाणे तु राक्षसः प्रहसन्निव श्रेष्ठं दिश्या
प्राप्तोऽसि दुर्मते मम मातृश्मसुर्भ्राता रावणो राक्षसाधिपः रामेण दुर्बुद्धे स्त्रीहेतोः पुरुषाधमा च सर्वं मया क्षान्तं रावणस्य कुलक्षयम् अवज्ञां पुरतः कृत्वा मया यूयं विशेषतः हताश्च हि मे सर्वे परिभूतास्तृणं यथा भूताश्चैव भविष्याश्च यूयं च पुरुषाधमा तस्य ते युद्धकामस्य युद्धं दास्यामि दुर्मते पञ्चमुहूर्तं तु यावदायुधमानये यादृशं तुभ्यं सज्जये यावदयुधम् तमुवाच शत्रुघ्नः क्व मे जीवनं गमिष्यसि शत्रुर्यदृच्छया दृष्टो न मोक्तव्यः कृतात्मना विक्लवया बुद्ध्या प्रसरं शत्रवे गतौ सहतो मन्दबुद्धिस्त्वाद्यथा कापुरुषस्तथा दृष्टं कुरु जीवलोकं शरे दृष्टं कुरु जीवलोकं शरैश्चितैः स्वां विविधैर्नयामि यमस्य गेहाभिमुखं हि पापं रिपुं त्रिलोकस्य च राघवस्य श्रीमद्रामायणे उत्तरकाण्डे 68तमः सर्गः अथ 69तमः सर्गः ॐ तच्छ्रुत्वा भाषितं तस्य शत्रुघ्नस्य महात्मनः तिष्ठतिष्ठेति चाब्रवीत् पाणौ पाणिं विनिष्पिष्य दन्तान् शार्दूलमाह्वयामास च सकृत् करुणानं तथा वाक्यं लवणं घोरदर्शनं शत्रुघ्नो देवशत्रुघ्न इदं वचनमब्रवीत् शत्रुघ्नस्तथा जातो यथान्ये निर्जितास्त्वया मद्यपानाभिहतो व्रजत्वं यमसादनं षयोऽप्यद्यमापात्मन्मया त्वान्निहतं रणे पश्यन्तु विप्रा विद्वांसस्त्रिदशा इव रावणम् त्वयि बद्बाणनिर्दग्धे पतितेऽद्य निशाचरा पुरे जनपदे चापि क्षेममेव भविष्यति अद्य मद्बाहुनिष्क्रान्तः शरो वज्रनिभाननः प्रेक्ष्यते हृदयं पद्मशुरिवार्कजः तो महावृक्षं लवणः क्रोधमूर्च्छितः शतक्षेपसततं शतथाच्छिनत् दृष्ट्वा विफलं कर्म राक्षसः पुनरेव तु पादपान् सुबहून् गृह्य शत्रुघ्नाया सृजद्बली शत्रुघ्नश्चापि तेजस्वी वृक्षानापततो बहून् ततो बाणभयं वर्षं व्यसृजद्राक्षसो रसी शत्रुघ्नो वीर्यसम्पन्नो विव्यथेन स राक्षसः प्रहस्य लवणो वृक्षमुद्यं यवीर्यवान् क्षोरं शस्त्राङ्गसमूमोहवै तस्मिन् निपतिते वीरे हाहाकारो महानभूत् क्षीणां देवसङ्घानां गन्धर्वाप्सरसां तथा अवज्ञागतो हतं शत्रुघ्नं भुवि पातितम् रक्षोलब्धान्तरमपि न विवेश स्वमालयम् नापि शूलं प्रजग्राह तं दृष्ट्वा भुवि पातितम् ततो हत इति ज्ञात्वा तान् भक्षान् समुदावहत् लब्धसंज्ञस्तु पुरस्तस्थौ धृतायुधः शत्रुघ्नो वै पुरद्वार ऋषिभिः सम्प्रपूजितः दिव्यममोघं तं जग्राह शरमुत्तमम् ज्वलन्तं तेजसा घोरं पूरयन्तं दिशो दिश वज्राननं वज्रवेगं मेरुमन्दरसन्निभम् नतं पर्वः सर्वेषु संयुगेष्वपरा ॐ पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणग्रस्वाहा ॐ नारायण परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वन्नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः स्वाहा ॐ यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः स्वाहा ॐ अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखग्रः स्वाहा ॐ अधोनिष्ट्यावितस्त्यान्तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् स्वाहा ॐ सन्ततगुं शिलाभिस्तुलम्बत्याकोशसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितग्रः स्वाहा ॐ तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधः शायीरश्मयस्तस्य सन्तता स्वाहा ॐ सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः स्वाहा ॐ नीलतो यदमध्यस्थाद्विद्युल्लेखे वभास्वरा नीवारशूकवत्तन्वी पीताभा स्वत्यणूपमा स्वाहा ॐ तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स
स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षरः परमस्वराट् स्वाहा सर्वत्र श्रीमन्नारायणाय नमः। ॐ तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ सहस्रशीर्षा ॐ अभ्यस्य पारे भुवनस्य मध्ये नाकस्य पृष्ठे महतो महीयान् शुक्रेण ज्योतिगुंषि समरप्रविष्टः प्रजापतिश्चरति गर्भे अन्तस्वाहा ॐ यस्मिन्निदगुं सञ्च विचैति सर्वं यस्मिन् देवा अधिविश्वे निषेदुः
तदेव भूतं तदु भव्यमा इदं तदक्षरे परमे व्योमं स्वाहा ॐ येनावृतं खञ्च दिवं महीं च येनादित्यस्तपसि तेजसा भ्राजसा च यमन्तः समुद्रे कवयो वयन्ति गदक्षरे परमे प्रजा स्वाहा ॐ यतः प्रसूता जगतः प्रसूतितो येन जीवान् व्यचसर्ज भूम्याम् यदोषधीभिः पुरुषान् पशुभुश्च विवेशभूतानि चराचराणि स्वाहा ॐ अतः परन्नान्यदणीयसुगं विपरात् परं यन्महतो महान्तम् यदेकमव्यक्तमनन्तरूपं विश्वं पुराणं तमसः परस्तात् स्वाहा ॐ तदेवर्तं तदु सत्यबाहुस्तदेव ब्रह्म परमं कवीनाम् इष्टापूर्तं बहुधा जातं जायमानं विश्वं बिभर्ति भुवनस्य नाभिः स्वाहा ॐ तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमाः तदेव शुक्रममृतं तद्ब्रह्म तदापः स प्रजापतिः स्वाहा ॐ सर्वे निमेषा जज्ञरे विद्युतः पुरुषादधि कलामुहूर्ताः काष्ठाश्चाहोरात्राश्च सर्वशः स्वाहा ॐ अर्धमासा मासा ऋतवः संवत्सरश्च कल्पन्ताम् स आपः प्रदुभे उभे इमे अन्तरिक्षमथो सुवः स्वाहा ॐ नैनमूर्ध्वन्न तिर्यञ्चन्न मध्ये परिजग्रभत न तस्येषे कश्चन तस्य नाम महद्यश स्वाहा ॐ न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनम् यङ्करन्दसी अवसातस्तभाने अभ्यैक्षेतां मनसारे जवाने यत्राधिसूर उदितौ चेति कस्मै देवाय हविषा विधेम स्वाहा ॐ येन द्यौरुग्रा पृथिवी च दृढे येन सुमस्तभितं येन नागः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम स्वाहा ॐ आपो हयद्बृहती गर्भभागं दक्षं दधाना जनयन्ती रग्निम् अतो देवानां निरवर्तता सुरेकः कस्मै देवाय हविषा विधेम स्वाहा ॐ यश्चिदापो महिना पर्यपश्यन् दक्षं दधाना जनयन्ती रग्निम् यो देवेष्वधिदेव एक आसीत् तस्मै देवाय हविषा विधेम स्वाहा इत्यष्टौ ॐ एष हि देवः प्रतिशो न सर्वाः पूर्वो विजातः सुगर्भे विजायमानस्य गरिष्यमाणः प्रतिगृहास्तिष्ठति विश्वतो मुखः स्वाहा ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तमुत विश्वतस्पात् तं बाहुभ्यान्नमति संवतत्रयेद्या वा पृथिवीजनगजदेवैकः स्वाहा ॐ येनस्तत्पश्यन् विश्वा भुवनानि विद्वान् यत्र विश्वं भवत्येकनीलम् यस्मिन् निलगुं सञ्चमिथैकगुं स ओतः प्रोतश्च विभुः प्रजासु स्वाहा ॐ पृथद्वोचे अमृतं न विद्वान् गन्धर्वो नाम निहितं गुहासु तेन पदा निहिता गुहासु यस्तद्वेद सवितुः पितासु स्वाहा ॐ स नोमर्जनिता विधाता नामानि वेद भुवनानि विश्वाः यत्र देवा अमृतमानशाना तृतीये धामान्यभ्यैरयन्तः स्वाहा ॐ परित्यागाभिमेघं च सद्यः परिलोकान् परिदिशः परिसुभः ततस्य तत्त्वं ततं विचर्य तदपश्य तदभवप्रजासु स्वाहा ॐ परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजातस्यात्मनात्मानमभिसम्बभूव स्वाहा ॐ सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यं तनिमेधायासु स्वाहा ॐ उद्दीप्यस्मजातवेदोपघ्नन्निरतिं मम पुण्यमामहजीवनं च दिशो दिशः स्वाहा ॐ मानो हि पुंसीज्जातवेदो गावश्वं पुरुषं जगत् अभिभ्रतगहि श्रियापारिपादय स्वाहा उपस्पृश्य अस्य कर्मणः होमप्रतिष्ठा सिद्ध्यर्थं वृद्धिकामः जजादिहोमं करिष्ये सर्वेणाद्यमादाय अथ जजादिहोमं कुर्यात्
ॐ चित्तं च स्वाहा ॐ चित्तिश्च स्वाहा चित्याय नमः ॐ आकूतं च स्वाहा आकूताय नमः ॐ आकूतिश्च स्वाहा आकूत्याय नमः ॐ विज्ञातं च स्वाहा विज्ञाताय नमः ॐ विज्ञानं च स्वाहा विज्ञानाय नमः ॐ मनश्च स्वाहा मनसाय नमः ॐ चक्वरीश्च स्वाहा चक्वरीभ्यः नमः ॐ नर्षश्च स्वाहा नर्षाय नमः ॐ पूर्णमासश्च स्वाहा पूर्णमासाय नमः ॐ बृहच्च स्वाहा बृहताय नमः ॐ बृहन्तरं च स्वाहा बृहन्तराय नमः ॐ प्रजापतिर्जयानिन्द्राय वृष्णे प्रायच्छदुग्रः पृतराज्येषु तस्मै विषः समनवन्तः सर्वाः स उग्रः स हेहव्यो बभूव स्वाहा प्रजापतये नमः ॐ अग्निर्भूतानामधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा ज्येष्ठानामधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा ज्येष्ठानामधिपतये नमः पृथिव्या अधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा पृथिव्या अधिपतये नमः वायुरन्तरिक्षस्याधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा वायुरन्तरिक्षस्याधिपतये नमः सूर्योदिवोऽधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा दिवोऽधिपतये नमः नक्षत्राणामधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा नक्षत्राणामधिपतये ॐ बृहस्पतिर्ब्रह्मणोऽधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा ब्रह्मणोऽधिपतये नमः सत्यानामधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा सत्यानामधिपतये नमः वरुणोपामधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा राजापामधिपतये नमः समुद्रस्रोत्यानामधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा स्रोत्यानामधिपतये नमः साम्राज्यानामधिपतिः तन्मावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा साम्राज्यानामधिपतये नमः सोम औषधीनामधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा औषधीनामधिपतये नमः सविता प्रसवानामधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा प्रसवानामधिपतये नमः विष्णुः पशूनामधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा पशूनामधिपतये नमः स्पृश्या ॐ कृष्णारूपाणामधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा रूपाणामधिपतये नमः विष्णुः पर्वतानामधिपतिः समावत्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा पर्वतानामधिपतये नमः मरुतो गणानामधिपतयस्तेवावन्नस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा गणानामधिपतिभ्य नमः पितामह पितरः पितामहः परे परे तथा आस्ततामहः इह भावता अस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहोत्याग स्वाहा देवताभ्य नमः उपस्पृश्य गन्धर्वस्तस्यौषधयोऽप्सरस ऊर्जो नाम स इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा तथाम्ने गन्धर्व
गन्धर्वायेदन्नमः ताभ्य स्वाहा ऊर्भ्य ऊर्भ्य इदन्नमः संहितो विश्वसावा सूर्यो गन्धर्वस्तस्य मरीचयोऽप्सरस आयुवो नाम इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा विश्वसाम्ने सूर्याय गन्धर्वायेदन्नमः ताभ्य स्वाहा अप्सरोभ्य आयुभ्य इदन्नमः ॐ सुषुम्नः सूर्यरश्मिश्चन्द्रमा गन्धर्वस्तस्य नक्षत्राण्यप्सरसो भेकुरयो नाम इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा सूर्यरश्मये चन्द्रमसे गन्धर्वायेदन्नमः ताभ्य स्वाहा नक्षत्रेभ्योऽप्सरोभ्यो भेकुरिभ्य इदन्नमः ॐ भुज्युः सुवर्णो यज्ञो गन्धर्वस्तस्य दक्षिणा अप्सरसस्तवा नाम इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा यज्ञाय गन्धर्वायेदन्नमः ताभ्य स्वाहा अप्सरोभ्यस्तवाभ्य इदन्नमः ॐ प्रजापतिर्विश्वकर्मा मनो गन्धर्वस्तस्य सामान्यप्सरसो वह्नयो नाम इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा विश्वकर्मणे मनसे गन्धर्वायेदन्नमः ताभ्य स्वाहा अप्सरोभ्यो वह्निभ्य इदन्नमः ॐ इशिरो विश्वव्यचावातो गन्धर्वस्तस्यापोऽप्सरसो बुधा नाम इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा विश्वविजसे वाताय गन्धर्वायेदन्नमः ताभ्य स्वाहा अप्सरोभ्यो मुदाभ्य इदन्नमः ॐ भुवनस्य पते यस्य त उपरि गृहा इह च सनोरास्वाज्यानि गुंरायस्पोषगुं सुवीर्यगुं संवत्सरेणागस्वस्तिग् स्वाहा भुवनस्य पत्य इदन्नमः ॐ परमेष्ठ्यधिपतिर्मृत्युर्गन्धर्वस्तस्य विश्वमप्सरसो भुवो नाम इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा परमेष्ठ्यधिपतये मृत्यवे गन्धर्वायेदन्नमः ताभ्य स्वाहा अप्सरोभ्यो भूभ्य इदन्नमः ॐ सुक्षितिः सुभोगिर्भद्रकृत्सुवर्वान् पर्जन्यो गन्धर्वस्तस्य विद्युतो अप्सरसो रुचो नाम इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा सुक्षितये सुभूतये भद्रकृते सुवर्वते पर्जन्याय गन्धर्वायेदन्नमः ताभ्य स्वाहा अप्सरोभ्यो रुभ्य इदन्नमः ॐ दूरे तिरप्रणयो मृत्युर्गन्धर्वस्तस्य प्रजा अप्सरसो भीरुवो नाम इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा हेतये मृणयाय मृत्यवे गन्धर्वायेदन्नमः ताभ्य स्वाहा अप्सरोभ्यो भीरुभ्य इदन्नमः ॐ चारुः कृपणकाशी कामो गन्धर्वस्तस्याधयो अप्सरसः शोचयन्तीर्नाम इदं ब्रह्मक्षत्रं पातुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा कृपणकाशिने कामाय गन्धर्वायेदन्नमः ताभ्य स्वाहा अप्सरोभ्यः शोचयन्तीभ्य इदन्नमः ॐ सनो भुवनस्य पते यस्य त उपरि गृहा इह च उरु ब्रह्मणे स्मै क्षत्राय महि शर्म यच्छ स्वाहा भुवनस्य मध्ये ब्रह्मणोऽधिपतय इदन्नमः प्रजापतिं मनसा ध्यायन् वाङ्नियमलोपप्रायश्चित्तार्थमिदं विष्णुस्त्रियम्बकमिति ऋत्विङ्मौढ्यप्रायश्चित्तार्थं यद्विद्वागुंस इति स्कन्दादिदोषप्रायश्चित्तार्थमस्कान्द्योरिति मिन्दादिदोषप्रायश्चित्तार्थं जन्म आत्मन इति समस्तभयाद्यपद्रवदोषनिहरणार्थं पुनरग्निश्चक्षुरिति अग्निपघातप्रायश्चित्तार्थं पुनस्त्वादित्या इति सर्वप्रायश्चित्तार्थं भूर्भुवस्सुवरिति एतैर्मन्त्रैराज्याहुतिर्होष्यामि ॐ अनाज्ञातं यदाज्ञातं यज्ञस्य क्रियते मिथो अग्नेतस्य कल्पयत्वं ह्यवेत्थ यथा तथग् स्वाहा अग्नय इदन्नमः ॐ पुरुषसंहितो यज्ञो यज्ञः पुरुषसंहितः अग्ने तदस्य कल्पयत्वं ह्यवेत्थ यथा तथग् स्वाहा अग्नय इदन्नमः ॐ यत्पाकत्रा मनसा तेन दक्षान यज्ञस्य मन्वते वर्तासः अग्निष्टद्धोता आकृतविद्विजाननिजिष्ठो देवामृतशो यजाति स्वाहा अग्नय इदन्नमः वन्दो अग्ने वरुणस्य विद्वान् देवस्य हेडोपजासीष्ठाः यजिष्ठो वह्नितमशोषुकानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्वत्स्वाहा अग्ने वरुणाभ्यामिदन्नमः ॐ सत्त्वन्नो अग्ने वमो भवति नेदिष्ठो अस्या उषसो व्युष्टौ अवयक्ष्मनो वरुणकुम्रराणो वीहिमृडीकगुं सुहवो न एधि स्वाहा अग्ने वरुणाभ्यामिदन्नमः आभिर्गीर्भिर्यदतो न ऊनमाप्याजय हरिवो वर्धमानः
यदा स्तोतृभ्यो महि गोत्रारुदासि भूयिष्ठभाजो अधते स्क्याम स्वाहा हरिवते वर्धमानाय तन्नमः ॐ इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पागं सुरे स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकविमबन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा जयाय तन्नमः ॐ यद्विद्वागुंसो यदविद्वागुंसो बुग्धाः कुर्वन्त्युर्पिजः अग्निर्मातस्पादेन सश्रद्धा देवी च मुञ्चतात् स्वाहा श्रद्धाभ्यामिदन्नमः ॐ अस्कान्द्योः पृथिवीमस्कानुषभो युवागाः स्कन्ने मा विश्वा भुवना स्कन्नो यज्ञः प्रजनयतु अस्कानजनिप्राजन्या स्कन्नाज्जायते वृषा स्कन्नात् प्रजनिषीमहि स्वाहा स्कन्नादिभ्यो देवताभ्य इदन्नमः ॐ जन्म आत्मनो बिन्दाभूदग्निस्तत्पुनराः जातवेदा विचर्षणि स्वाहा जातवेदसे विचर्षणाय इदन्नमः ॐ पुनरग्निश्चक्षुरदात् पुनरिन्द्रो बृहस्पतिः पुनर्मे अश्विना युवञ्चक्षुराधत्तभक्ष्यो स्वाहा बृहस्पत्यश्विभ्य इदन्नमः ॐ पुनस्त्वादित्या रुद्रावसवः समिन्धताम् पुनर्ब्रह्माणो वसुनीथ यज्ञैः घृतेन त्वं तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः स्वाहा ॐ भूर्भुवः सुवः स्वाहा ॐ ततः होमसम्पूर्णता सिद्ध्यर्थं पूर्णाहुति होमं करिष्ये द्वादश गृहीतेनाज्येन सृकं पूरयित्वा 1 2 3 4 5 6 7 8 9 10 11 12 ॐ सप्तते अग्ने समिधः सप्तजिह्वाः सप्तर्षयः सप्तधावप्रियाणि सप्तहोत्राः सप्तधात्वा यजन्ति सप्तयोनीराप्रणस्वा हृतेन स्वाहा अग्नये सप्तवत इदं नमः पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति हस्तं प्रक्षाल्य प्राणायाम्या विष्णुः संकल्प प्रभृत्येता पर्यन्तं नाना प्रकारेण सभागतदोषहरणार्थं सर्वप्रायश्चित्तं होष्यामि ॐ भूर्भुवः स्वः स्वाहा प्रजापतय इदं नमः ॐ अदितेन्वमग्रस्थाः ॐ अनुमतेन्वमग्रस्थाः ॐ सरस्वतेन्वमग्रस्थाः ॐ देवसवितः प्रासादीः प्रणीता स्वपानीज